चिंतामणि स्तोत्र। श्रीदत्तहानुसूया सुतः अत्रिपुत्रो ऋषिवरः ऋषिवंशो जटाधारी चिरायुर्विशदिगम्बरः अमोघरूपः भिक्षुश्च सिंहशृङ्गनिवासी च व्याघ्ररूपः सदा रम्यः नमो द्वादश नामने वाक्वरदः सत्यवाणी ब्रह्मचारी सदा गूढः नित्याटनः पिषेद्वाहि उद्धारो मुक्तिदायक नित्यमुक्तो गुरुरूपः श्वापदारिः सुखावहः इति 12 नामानि चतुर्विंशतिः सर्वशः इति चिन्तामणि स्तोत्रम् अत्रिसुतमहात्मनः 24 पाठेन अत्रिपुत्रो भवेद्वशी दिने शुक्रकृते स्नाने एकाग्रमनसा पठेत् आवर्तेन सहस्रेण लभते वाञ्छितं फलम् लभते वाञ्छितं फलम् लभते